अभिवादये। अयमहमस्मि तेजप्रकाशः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखवार्ताः। पश्चिमबङ्गालराज्ये विधानसभा निर्वाचनाभियानं तीव्रीभूतम्। एतस्मिन् क्रमे प्रधानमन्त्री नरेन्द्रमोदी अद्य तिस्रः जनसभाः सम्बोधयेत्। अपरतः गृहमन्त्री अमितशाहोऽपि प्रचाराभियाने सन्नद्धः। विदेशमन्त्रिणः डॉक्टर एस जयशङ्करस्य मॉरिशस् देशस्य यात्रा सम्पन्ना। उभयोर्देशयोः मध्ये स्वास्थ्य शिक्षाधारभूत संरचना सदृशेषु विशिष्टेषु क्षेत्रेषु अभवत् सन्धिः। अद्य गच्छेत् विदेशमन्त्री संयुक्ताराबमीरात् इत्यस्य यात्रायै। विदेश सचिवस्य विक्रम मिश्री इत्येतस्य संयुक्तराज्यामेरिका देशस्य यात्रा सम्पन्ना। परमाणुर्जाङ्गारवातीकरण LPG वातीन्धन निर्यात सदृशेषु नवीन क्षेत्रेषु रणनीतिक संधिपरा विशिष्टा अभवत् चर्चा। ईरान संयुक्तराज्यामेरिका देशयोः मध्ये अद्य स्यात् इस्लामाबाद स्थाने शान्तिवार्ता। तावद् विदेशमन्त्रिणः अब्बास अरागची इत्येतस्य नेतृत्वे ईरानदेशीय दलं प्राप्तं पाकिस्तानं। वार्तायाः प्राक् डोनाल्ड ट्रम्प इत्येतस्य आगतं वक्तव्यं संयुक्तराज्यामेरिका देशः सर्वस्थितौ अवश्यम् उद्घाटयेत् हॉर्मुज़ सामुद्रिकपोतमार्गम्। लेबनान इज्रायेल इत्येतयोर्मध्ये संघर्षविरामप्रयासाः सन्ततिविभूताः। संयुक्तराज्यामेरिका देशः कुर्यात् मध्यस्थतां। वाशिङ्ग्टन् नगरे स्यात् मंगलवासरे संघर्षविराममालक्ष्य समुपवेशनम्। अथ चन्द्रमसः ऐतिहासिकयात्रां विधाय अद्य चतुरः अन्तरिक्षयात्रिणः आदाय प्रत्यावर्तितं नासा संस्थायाः अन्तरिक्षयानं। यद्धि प्रशान्तमहासागरे सैन् डिएगो इति तटवर्ती नगरस्य सकाशं विशेषेणावतीर्णम्। अथ वार्ताः विस्तरेण। पश्चिमबङ्गालराज्ये विधानसभा निर्वाचनाभियानं तीव्रतरं जायमानम् अस्ति। अद्य तावत् तत्र प्रधानमन्त्री नरेन्द्रमोदी तिस्रः जनसभाः सम्बोधयेत्। वस्तुतः जनसभानाम् एतासाम् आख्या विजयसङ्कल्पसभा इति अस्ति। ध्यातव्यमस्ति यत् केन्द्रीय गृह सहकारिता मन्त्री अमितशाहोऽपि अद्य तत्र प्रचाराभियाने सन्नद्धः दृष्टिगतः स्यात्। तावत् ह्यः पश्चिमबङ्गाल विधानसभा निर्वाचनम् अभिलक्ष्य भारतीय जनता पार्टी इत्येतेन दलेन कोलकातानगरे स्वीयं घोषणापत्रं प्रकाशितम्। भाजपा इत्येतस्य दलस्य वरिष्ठः नेता अथ केन्द्रीय गृहमन्त्री अमितशाहः दलस्य संकल्पपत्रं प्रकाशितवान्। अत्रावसरे राज्यस्य भाजपा इति दलस्य अध्यक्षः अथ सांसदः शमीक भट्टाचार्यः, नेता प्रतिपक्षः शुभेन्दु अधिकारी, केन्द्रीय मन्त्री सुकान्त मजूमदारः, शान्तनु ठाकुरः, संकल्पपत्र समितेः अध्यक्षः तापस रॉयः च उपस्थिताः आसन्। अत्रान्तरे अमितशाह उक्तवान् यत् भाजपा इत्येतस्य दलस्य संकल्पपत्रं कृषकेभ्यः, पश्चिमबङ्गालराज्यस्य युवभ्यः अथ महिलाभ्यः नवं मार्गं प्रदर्शयेत्। संकल्प पत्र बंगाल के हर तबके में व्याप्त गहरी निराशा से बाहर निकलने का एक मार्ग है। इस संकल्प पत्र के अंदर कृषि बर्बाद होने से कई प्रकार की आशंकाओं से घिरे किसान को एक नया मार्ग दिखाएगा। बेरोजगार युवा और भय से त्रस्त महिलाओं को भी एक नया मार्ग दिखाएगा। तावत् केन्द्रीय गृहमन्त्री अमितशाह इतोपि उक्तवान् यत् पश्चिमबङ्गालवासिनः परिवर्तनं समीहन्ति। सममेव असौ एतदपि प्रतिपादितवान् यत् षण्मासावधौ एव पश्चिमबङ्गाले यूनिफॉर्म सिविल कोड अर्थात् समान नागरिक संहिता प्रवर्तयिष्यते।
भारतीय जनता पार्टी शासित कई राज्यों ने कॉमन सिविल कोड, यूनिफॉर्म सिविल कोड लागू किया है। हम 6 माह के अंदर ही बंगाल के अंदर यूसीसी को लागू कर कर सभी नागरिकों के लिए एक ही कानून बंगाल में हो, वो सुनिश्चित करेंगे। पश्चिम बंगाल विधानसभा निर्वाचनस्य द्वितीय चरणपरस्य 24,000-अधिकैकशतासनेभ्यः प्रपूरितानां नामाङ्कनपत्राणाम् अन्वीक्षणं विगतदिने समाचरितं। तावत् प्रत्याशिनः एप्रिल मासस्य 13 दिनाङ्कं यावत् नाम प्रत्यावर्तनं कर्तुम् अर्हन्ति। अवधेयमस्ति यत् द्वितीयचरणस्य मतदानम् एप्रिल मासस्यैव 29 दिनाङ्के नियतमस्ति। तावत् नीतीशकुमारः विगतदिने राज्यसभायाः सदस्यत्वेन शपथं गृहीतवान्। सभापतिः सीपी राधाकृष्णन् इत्यसौ नीतीशकुमारं राज्यसभायाः सदस्यत्वेन शपथम् अकारयत्। ध्येयमस्ति यत् नीतीशकुमारः प्रथमं तावत् राज्यसभायाः सांसदरूपेण शपथं गृहीतवान्। अत्रान्तरे नीतीशकुमारेण सह जेपी नड्डा, निर्मला सीतारमणः, अर्जुन राम मेघवालः अथ अनेके वरिष्ठाः नेतारः च तत्र उपस्थिताः अभवन्। पेट्रोलियम एंड नेचुरल गैस इत्येतस्य मन्त्रालयस्य संयुक्त सचिवपदासीनया सुजाता शर्मा इत्यसौ उक्तवती यत् देशे पर्याप्ता वातीन्धनगता समुपलब्धिः अस्ति इति तया सूचितं यद् वैश्विकपरिस्थितिक्रमे अपि भारत प्रशासनं वातीन्धनोपभोक्तारः यथा पीडिता न स्युः तथा कार्याणि विधीयमानानि सन्ति इति। उत्तर प्रदेशे निर्वाचनायोगेन ह्यः अंतिम मतदातृ सूची सम्प्रकाशिता। अंतिम निर्वाचक नामावल्याः अनुसारेण राज्ये 39,13,00,000 कोटितः अपि अधिकसंख्याकाः मतदातारः सन्ति, यत्र 30,00,000 कोटिसंख्याकाः पुरुषाः, 9,00,000 कोटिसंख्याकाः महिलाः समाहिताः सन्ति। मध्यप्रदेशस्य रायसेन जनपदे एप्रिल मासस्य 11तः 13 दिनाङ्कं यावत् ऐषमः उन्नत कृषि महोत्सवः इत्याख्यः कार्यक्रमः आयोजितः भवेत्। मध्यप्रदेशस्य राजधान्यां नाम भोपालनगर्यां केन्द्रीय कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहान इत्यसौ पत्रकार संबोधन कार्यक्रमे एतस्मिन् विषये सूचितवान्। तेनोक्तं यत् अवसरः अयं कृषकेभ्यः ऐतिहासिकः अस्ति। केन्द्रीय कृषि मंत्री उक्तवान् यत् महोत्सवपरः एषः न केवलः प्रदर्शनीपरः एव कार्यक्रमः भवेत्, अपितु व्यापक प्रशिक्षण शिबिरत्वेन अपि सिद्धः स्यात्। यदीयम् उद्देश्यम् अस्ति यत् कृषकाः उन्नत कृषि प्रविधिभिः परिचिताः भवेयुः इति। तावत् तेन इतोपि उक्तं यत् एतस्मिन् महोत्सवे विशेषतः कृत्रिम बुद्धिमत्तोपयोगः, ड्रोन संबद्धः प्रविधि, अत्याधुनिक प्रविधियुता सेचन प्रणाली, ऋत्वाधृत शस्य योजना च इत्येतेषु विषयेषु अधिकाधिकं बलं प्रदीयेत। रायसेन जनपदस्य दशहरा मैदान इत्यत्र आयोक्ष्यमाणे एतस्मिन् त्रिदिवसीय महोत्सवे प्रायः 20 सत्राणाम् आयोजनं भवेत्, यत्र कृषकेभ्यः उन्नत बीजानां, समुचित शस्य प्रबन्धनस्य, जल संरक्षणस्य, आंकिकीय कृषेः च विषयेषु सविशेषं ज्ञापनं विधीयेत। वस्तुतः एतस्य आयोजनस्य मुख्यम् उद्देश्यं तु कृषकाणाम् आधुनिक प्रविधिभिः सह समुचितरूपेण संयोजनमस्ति, येन समेषां हि कृषकाणाम् अधिकाधिक शस्योत्पादन पुरस्सरम् आयः प्रवर्धितः स्यात्। पेट्रोलियम नेचुरल गैस इत्याख्यस्य मन्त्रालयस्य मन्त्री हरदीप सिंह पुरी कतर देशस्य द्विदिवसीय यात्रायां वर्तते। सः दोहानगरे तत्रत्य ऊर्जा राज्यमन्त्रिणम् अथ ऊर्जाध्यक्षं मुख्य कार्यकारिणं च साद शेरिदा अलकावी इत्यमुम् अमिलत्। एतदवसरे उभाभ्यां मन्त्रिभ्यां भारत कतर देशयोः मध्ये रणनीतिक सम्बन्धानां समस्त चरणेषु चर्चा विहिता। चर्चाक्रमे व्यापार, निवेशोर्जा, संस्कृति, जनसम्बन्धाः सम्मिलिताः अभवन्। उभाभ्यां मन्त्रिभ्यां तावत् वैश्विकोर्जापूर्ति व्यवधानं समाप्तं कर्तुं, सामान्यस्थितिं च विधातुं सबलं विचारविमर्शः विहितः। अत्र आगामि सप्ताहेषु नियमितरूपेण सम्पर्कं सततं साधयितुमपि ऐकमत्यम् अभिव्यक्तम्। विदेशमन्त्रिणः डॉक्टर एस जयशंकरस्य मॉरिशस देशस्य यात्रा सफलं सम्पन्ना। तत्र स्तुतः उभयोः देशयोः मध्ये स्वास्थ्य शिक्षाधारभूत संरचना सदृशेषु विशिष्टेषु क्षेत्रेषु सन्धिः अभवत्।
तावत् अद्य विदेशमन्त्री संयुक्ताराबमीरात् इत्यस्य यात्रायै अपि गच्छेत्। विदेशसचिवस्य विक्रम मिश्री इत्येतस्य संयुक्तराज्यामेरिकादेशस्य यात्रा सम्पन्ना। परमाणुर्जा अङ्गारवातीकरण LPG इति वातीन्धन निर्यातसदृशेषु नवीनक्षेत्रेषु अपि रणनीतिकसन्धिपरा विशिष्टा चर्चा अभवत्। ईरान संयुक्तराज्यामेरिकादेशयोः मध्ये अद्य स्यात् इस्लामाबादस्थाने शान्तिपूर्णा वार्ता। तावद् विदेशमन्त्रिणः अब्बास अरागची इत्येतस्य नेतृत्वे ईरानदेशीयं दलं प्राप्तं पाकिस्तानं प्रति। वार्तायाः प्राक् डोनाल्ड ट्रम्प इत्येतस्य वक्तव्यं सम्मुखमागतं यत् संयुक्तराज्यामेरिकादेशः सर्वस्थितौ हॉर्मुज़ सामुद्रिकपोतमार्गम् अवश्यमेव उद्घाटयेत्। लेबनान इस्राएल इत्येतयोर्मध्ये संघर्षविरामः प्रयासाः तीव्रीभूताः सन्ति। संयुक्तराज्यामेरिकादेशः तावत् मध्यस्थतां निभालयेत्। वाशिङ्ग्टन् नगरे अद्य मंगलवासरे संघर्षविराममालक्ष्य समुपवेशनं स्यात्। चन्द्रमसः ऐतिहासिकयात्रां विधाय अद्य 4 अन्तरिक्षयात्रिणः सद्य एव आदाय प्रत्यावर्तितम् अस्ति। नासा संस्थायाः अन्तरिक्षयानं यद्धि प्रशान्तमहासागरे सैन डिएगो इति तटवर्तीनगरस्य सकाशं विशेषेण अवतीर्णम्। प्रियाः वार्तावली वीक्षकाः, संस्कृतजगता सम्बद्धः वार्तावली इति कार्यक्रमः अद्य सायं 7:30 DD न्यूज़ वाहिन्या अर्थात् अत्रैव प्रसारितः स्यात्। एतस्य कार्यक्रमस्य पुनः प्रसारणं भवन्तः श्वः अर्थात् रविवासरे प्रातः 7 द्रष्टुं शक्नुवन्ति। पश्यन्तु तावत् कार्यक्रमेण सम्बद्धम् एतत् प्रचारचलच्चित्रम्। सद्भिरुपास्यते अद्भुत संस्कृति समन्वितं भारतम्। वयम् एकः इंटरलिंगुआ इत्यादि निर्माणं करोति जो संस्कृत प्लस प्लस इत्यादि अहं वदामि। संस्कृत तस्य केन्द्रे अस्ति। पश्यन्तु वार्तावलीं शनिवासरे सायं 7:30 पुनः प्रसारणं च पश्यन्तु रविवासरे प्रातः 7:00। एतद् वार्तासंस्करणम् इदानीं सम्पद्यते। अभिनवाभिर्वार्ताभिः सह वयं पुनरुपस्थास्यामः। तावत् मङ्गलं भूयात्।